वेदानाम् अनेक ऋषिकर्तृत्वे वेदशब्देभ्यस्तत्कृत्य विशेषान् अननुसन्धाय तेषां ऋषीणां सृष्टत्वानुपपत्तेरित्यतः इति यत एव इति हेतुलब्ध अर्थम् आह तथा च इति। इदानीम् उत्तरसूत्रम् अवतारयति। पूर्वसूत्रांशे किम् अवतारितम्? अतः प्रभवात् अतः अतएव च नित्यत्वम्। अतएव च। इदानीम् अग्रिमे सूत्रे उत्तरसूत्रे भवतु एवम् इति ये उत्तरसूत्रम् अवतारयति। अस्य अग्रे भवतु एवम् इति ये भाष्यं भाष्याणि जी चतुर्मुखस्य स्वयाने स्वमानेन तत्र अग्रे पठ्यतां सर्वेभ्यः ज्ञायते पुराणादिभ्यः। जी। चतुर्मुखस्य स्वमानेन परार्धद्वयरूपशतवर्ष जीविनः चतुर्युगसहस्ररूपैक ए रूपैक रूपैक एकैक दिवसात्मक अवान्तरकल्पल कल्पस्य अवसाने तावत्कालप्रमाणा रात्रिनैमित्तिकप्रलयः यत्र भूर्भुवः स्वः इति त्रैलोक्यं नश्यति महर्लोकादयः तिष्ठन्ति तदीय शतवर्षावसाने तावत्प्रमाणः कालः प्राकृतः प्रलयः यत्र ब्रह्माण्डादिकं सर्वै नश्यति प्रकृतिमात्रम् अवशिष्यते तत्रैव नैमित्तिकप्रलये भवतु वेदस्य अवस्थानम् प्राकृतप्रलये तु तन्न सम्भाव्यते न च प्रलयांतर जगत्सृष्टेरपि प्रागुदाहृतश्रुतिस्मृतिभ्यां वेदशब्दप्रभवत्वावगमात् प्राकृतनैमित्तिकप्रलयेऽपि तदवस्थानम् उपपादनीयम् इति वाच्यम् प्रकृतिमात्रावशेषे काले कथमपि उपपादनासंभवात् उदाहृत भाव्य अवान्तर सृष्टि विषयत्वोपपत्तेः ऋषीणां नामधेयानि याश्च वेदेषु दृष्टयः सर्वयन्तं प्रसृतीनां तान्येवैभ्यो ददात्यजः ऋषीणां नामधेयानि याश्च वेदेषु दृष्टयः सर्वयन्तं प्रसूतानां तान्येवैभ्यो ददात्यजः इति स्मृति सर्वयन्त इति विशेषणेन अवान्तरकल्पविषयत्वस्पष्टीकरणाच्च शर्वर्यन्त प्रलयात्यये नैमित्तिक प्रलयस्य अन्ते ब्रह्मणः स्वमानेन एक रात्रेः यदानीम् अवसानं भवति श्वः भूते तदानीं ब्रह्मा सम्पूर्णं प्रसुप्त प्रतिबुद्ध सुप्त प्रतिबुद्ध न्यायेन प्राक्तने सृष्टि प्राक्तने अहनि यत्किमपि अधीतं तत्सर्वं जानाति और तम् अनुसृत्य च वेदा तत्र सृष्ट्यादिकं रचयति। अतएव शर्वर्यन्ते शर्वरी रात्रिः तस्मात् पूर्वसूत्रोपवर्णितं वेदनित्यत्वम् अनुपपन्नमिति शङ्काभिप्रायः समाननामरूपत्वाच्च वृत्तौ वाप्यविरोधो दर्शनात् स्मृतेश्च तत्र वेदनित्यत्वं नैमित्तिकप्रलये पूर्वसूत्रे उपगतं पूर्वसूत्रे उपवर्णितं वेदस्य नित्यत्वं तत्र प्राकृतिप्रलये कथं भवितुमर्हति यदि यत्र महर्जनः तपः सत्यम् इत्यादि लोकानां प्रकृतौ अर्थात प्रकृत्यां सर्वं प्रकृतौ सर्वं प्रविलीयन्ते तो तत्र शब्दराशिः वेदस्य शब्दराशिः और वेदस्य किं नाम वेदराशिः अपि तत्र एव कथं न प्रविलीयते तो तत्र कथं वेदनित्यत्वम् अस्य समाधाने अग्रिमं सूत्रं प्रवृत्तं समान नाम रूपत्वात् च आवृतौ अपि अविरोधो तत्र समान नाम रूपत्वात् यथा पूर्वम् अकल्पयत् सूर्याचन्द्र छन्दांसि जज्ञिरे तस्मात् यजुस्तस्मादजायत इत्यादि पुरुषसूक्तेभ्यः अत्र देहली दीपन्यायः लगते। देहली दीपन्यायः जानाति? देहल्यां स्थापितेन दीपेन बहिरपि आलोक्यते अभ्यन्तरेपि आलोक्यते। एवमेव
वेदः स्वयं वेदः वेदस्य कर्तृत्व वेदस्य वेदस्य नित्यत्व विषये और प्रलयात्ये यथावत् ऋग्यजुः यथावत् नाम यथावत् रूप इत्यादीनाम् आवृत्तिर्भवति इत्यपि स्वयं वेदेनैव ज्ञायते। अतः स्वतः प्रमाणत्वं वेदानां स्वीक्रियते निरपेक्षरवत्वं वेदानां प्रामाण्ये प्रमाणान्तरस्य कस्यचित् अपेक्षा न भवति। तो वेदानां स्वतः प्रामाण्ये किं प्रमाणं वेदाः श्रुतिरेव प्रमाणम्। श्रुतिरेव प्रमाणम्। तो अत्र प्राकृतप्रलयौ अपि प्रलयावृत्तौ अपि अविरोधः। तो यथा समान रूप नाम रूपत्वाच्च द्वितीयेऽपि शर्वरीयन्ते यथा प्रोक्तं तदानीमपि वेदस्य नित्यत्वे कापि बाधा न आयाति कश्चिदपि विरोधः न भवति। आवृत्तौ अपि अविरोधः दर्शनात् स्मृतेश्च। दर्शनात् प्रत्यक्षं श्रुतिः अत्र प्रमाणम् और स्मृतयः अपि अत्र प्रमाणभूता। एतावता सूत्रार्थः आसीत्। अग्रे पठ्यताम्। तथा हि सर्वज्ञः सर्वशक्तिः सर्वविश्वाधिकः परमेश्वरः। तथा हि सर्वज्ञः सर्वशक्तिः विश्वाधिकः परमेश्वर आदिकर्ता प्रपंच संस्थानं स्मृत्वा तदाकारमेव पुनः प्रपंचं सृजति। वेद वेदा वेदानपि पूर्वानुपूर्व विशिष्टान् अनुस्मृत्य पुत्र पुत्रश्रुताय ब्रह्मणे प्रयच्छति। कथम अवगम्यते श्रुत्या स्मृत्या च सूर्याचन्द्रमसौ धाता यथा पूर्वं कल्पयत्। पुत्रभूताय ब्रह्मणे प्रयच्छति। एवं एवं स्वामिचरण पुत्रभूताय ब्रह्मणे ये प्रयच्छति। प्राचीनासु लिप्यक्षरेषु भकारः भिन्नतया लिख्यते। एवं प्रतीयते स्र लिखितं जी वर्तते। जी। ये हस्तलिखितायां प्रतियां तु ये भकारः वा श्वकारः वा इति निर्णय सम्यक् अधिगन्तुं न शक्यते। तो ये पुत्रभूताय ब्रह्मणे प्रयच्छति। पुत्रभूताय ब्रह्मणे प्रयच्छति। कथम अवगम्यते श्रुत्या स्मृत्या च सूर्याचन्द्रमसौ धाता यथा पूर्वम् अकल्पयत् दिवं च पृथिवीं चान्तरिक्षमथो सुवः। अत्र सुवः पाठः दृश्यते स्वामी। सुवः स्वः तत्र पाठभेदः क्वचित्। ये मन्त्रः तु मम मते ऋग्वेदस्य अन्तिमं वर्तते यद्वा समानसूक्तस्य पूर्वं वर्तते। दशममण्डले अन्तिमं सूक्तं समानसूक्तं संज्ञानसूक्तं समानसूक्तं समानसूक्तस्य पूर्वं वर्तते। ये केनचित् अधीतं वा ऋग्वेदः समानसूक्तस्य पूर्वं वा पश्चात् वा ऋतं च सत्यं चाभिधात् तपसोऽध्यजायत अघमर्षणसूक्तं सर्वान्ते वर्तते। सर्वान्ते यत् वर्तते तस्मिन् सूर्याचन्द्रमथौ मसौ धाता दिवं च पृथिवीं चान्तरिक्षमथौ स्वः एवं लिखितम्। जी। यो ब्रह्माणं विदधाति पूर्वम्। अत्र ऋग्वेदेपि स्वामीचरणः स्वः एव पाठः दृश्यते। स्वः अर्धसकार तस्य अग्रे वकारः विसर्गश्च एवं एवं स्वामीचरण। ऋतं च सत्यं चाभिद्धः तपसोऽध्यजायत ततो अभीधात् राजत्र। दीर्घं वर्तते। अभीधात् तपसोऽध्यजायत। जी जी अभिधात् तपसोऽध्यजायत ततो अभिधः इकारः राध्यजायत। इधात् तत्र गुणवृद्धिर्भविष्यति। जी जी स्वामीचरण। ततः समुद्रो वर्णवः समुद्राद्दर्णवादधिः संवत्सरो अजायत अहोरात्राणि विदधद् विश्वस्य मिषतो वशी सूर्याचन्द्रमसौ धाता यथा यथा पूर्वम् पूर्वम् अकल्पयत् अकल्पयत् दिवं च पृथिवीं चान्तरिक्षमथो स्वः। स्वः। एवं स्वामीचरण स्वः एव अस्ति अत्र। तो अत्र श्रुतिः नाम दर्शनात्। दर्शनं श्रुतिः स्मरणात् स्मृतिः स्मृतयः पुराणे इतिहासादीनि। यो ब्रह्माणं विदधाति पूर्वं यो वै वेदांश्च प्रहिणोति तस्मै इत्यादि श्रुतिः स्मृतिरपि अप एव ससर्जादौ तासु वीर्यमवासृजत्
तद्दण्डमभवद्धैमं सहस्रांशु समप्रभं तस्मिन् यज्ञे स्वयं ब्रह्मा सर्वलोकपितामहः ब्रह्माणं विदधे पूर्वं वेदानस्मै प्रयच्छति इत्यादिः। ततः प्रलयावृत्तौ अपि वेदानां नित्यत्वमेव। मतान्तरमाह मध्वादिषु असंभवात् असंभवादनधिकारं अनधिकारं जैमिनि। जैमिनिः। तो अस्य यः अस्माभिः अस्य विचारः समापितं वसिष्ठादीनां दिव्यज्ञानमाहात्म्यादिकं च यादिवर्णितं प्रत्यक्षादिभिः ब्राह्मणक्षत्रियादीनां विशिष्टदेशजातिकुलरूप आयु श्रुतवित्तसुखतेजसां मुक्तिपर्यन्त सकलपुरुषार्थसम्पादक अनाधिकारवतां वैशिष्ट्यं संपादनाधिकारवतां वैशिष्ट्यं गवाश्वादीनां दोहनवाहनाधिकृत्य तदुपयोगी संस्थानविशेषादिकं च यादृशम् अवगतं तादृशमेव प्राप्तव्यतया संकल्पयन्ते नान्यथा। तत्र मतान्तरं मध्वादिषु अधिकारः इति जैमिनी। मध्वादिषु अत्र मधु कश्चित् सम्प्रदायविशेषः नास्ति, मधुब्राह्मणः। जी। अच्छा, अत्र मध्व इत्यस्य अभिप्रायः मध्वसम्प्रदायस्य नास्ति। मधु आदिषु तत्र मधुब्राह्मणादिषु मधुविद्यादिषु देवानाम् अनधिकारः अनाधिकारः। मध्वादि इदानीं प्रसङ्गः किं वर्तते, देवानां कर्मसु अधिकारः न वा, वेदेधिकारः न वा, देवानां तत्र केचित्सु यदा बृहस्पतिसवे ब्राह्मणानाम् अधिकारः क्षत्रियाणां न हि, राजसूये क्षत्रियाणाम् अधिकारः ब्राह्मणानां न हि। एवं अधिकार अर्थित्व किं वर्तते, अधिकार अर्थित्व वैदुष्य और शास्त्र पर्युदास हेतुभ्यः देवतादीनाम् अधिकारः तत्र सर्वत्र वर्तते न वा वर्तते इति अत्र मीमांस्यते। तो काचित्सु विद्यासु देवतानाम् अधिकारः न विद्यते। स्वामीचरणाः, जी। तर्हि यत् यज्ञेन यज्ञमय जन्त देवा इति यत् मन्त्रम् अस्ति स्वामीचरणाः, तानि धर्माणि प्रथमान्यासन्। जी। तो अत्र देवादीनाम् अधिकारे असति प्रथमं सृष्टियज्ञं देवेभ्यः कथं विहितं। सत्यम्। अतः देवादीनाम् अस्ति एव अधिकारः। तो तत् किन्तु मध्वादिषु काचित्सु विद्यासु काचित्सु उपासनासु देवादीनाम् अधिकारः नास्ति। कथम् उपासनायाः प्राप्तव्यत्वात् तत्र किं वर्तते, उपासनया देवलोकप्रतिपत्तिकरः। यया उपासनया देवलोकप्रतिपत्तिर्भवति तत्र देवाः पूर्वमेव विराजमानाः। तो ते वराका देवा पुनः मनुष्यादयः भूत्वा उपासनया स्वयं स्व पदवीं कथं प्राप्तुमर्हन्ति। ते तु पूर्वमेव देवलोकं प्राप्ताः। तो उपासनया देवलोकप्रतिपत्तिकराः या काचन उपासना देवलोकप्रतिपत्तिकराः सन्ति तत्रापि देवतानाम् अधिकारः तत्र अर्थित्वाभावात् अर्थित्ववैकल्यात् तत्र देवादीनाम् अधिकारः नास्ति। तो एवम् अत्र मध्वादिषु असंभवात् अनधिकारं जैमिनी मते मधु विद्यायाम् असंभवात् तत्र देवतानाम् अधिकारः नैव सम्भवति। कथं न भवति इति अग्रे वक्ष्यति श्रीगण्डवाक्यं पठितम्। मधुविद्यादिषु वस्वादिदेवानाम् एव उपास्यत्वात् वसुत्वादीनामेव प्राप्यत्वाच्च वस्त्रादीनां कर्तृकर्मभावविरोधेन उपास्यत्वासंभवात् वस्वादीनां सतां वस्त्रादित्वं प्राप्तमिति प्राप्यत्वसंभवाच्च। वसु अष्टवसवः भवन्ति। तो मधु विद्यायां वसूनाम् अधिकार वसूनाम् उपास्यत्वं भवति। अष्टवसूनां मधु विद्यायाम् उपासना क्रियते। तो तत्र वसुत्वादीनामेव प्राप्यत्वात् च तत्र वसुभावं प्राप्नुवन्ति। वस्वादीनाम् इति वसुः तत्र धनपर्यायः अपि भवति। मधुविद्यया आढ्याः भवन्ति, वित्तं प्राप्यते तन्न, किन्तु वसूनाम् आदित्य वसवः रुद्र इत्यादि देवतानां भावं प्राप्यते।
तो तत्र पूर्वमेव देवताः तद्भावं प्राप्ताः एव वसवः देवता खलु, तो तत्र देवतानाम् अधिकारः न सम्भवति। कथम्? जी जी स्वामी चरण। यः पूर्वमेव IPS परीक्षाम् उत्तीर्णवान् स जी उत्क्वचित् नियुक्तः, तो तत्र एवं न वक्तव्यं तस्य पुनः IPS परीक्षायाम् अधिकारः नास्ति। तत्र अर्थित्ववैकल्यात् स तु न इच्छति, पूर्वमेव नियुक्तः किमर्थं पुनः IPS इत्यस्मिन् इत्यस्य कृते यतेत। एवमेव पूर्वमेव मधु वसु देवताभावं प्राप्ताः वसुवादयः किमर्थं मधुविद्याम् आसाद्य तत्र यत्न तत्र उपासनां कुर्युः, तत्र उपास्यत्वम् असम्भवात् अनधिकारः। अधिकारः कथं भवति? सामर्थ्यार्थित्वादिभिः। तत्र अर्थित्वाभावात् देवानां मधुविद्यादिषु अधिकारः नास्ति। कर्तृकर्मभावविरोधेन कर्तृकर्म भाव विरोधेन उपास्यत्वा संभवात् वस्वादीनां सतां वस्त्रादित्वं प्राप्तमिति प्राप्यत्व संभवाच्च तत्र वस्वादीनाम् अनधिकारणं जैमिनिः मन्यते। जैमिनी मते जी सर्वत्र तु नास्ति, किन्तु जैमिनी मते वसुवादीनाम् अनधिकारः। जी तत्र वसुवादीनाम् एव तत्र उपास्यत्वं भवति मधुविद्यायां वसवः वसुत्वादीनां अत्र पाठभेदे वसुत्वं वर्तते। वसुवादिदेवानामेव उपास्यत्वं वसुत्वादीनामेव उपास्यत्वं। तदेव वसुदेवभावं पूर्वमेव प्राप्ताः, अतएव तेषां कथमधिकारः तन्न सम्भवति इति जैमिनी आचार्यः मन्यते। जी जैमिनी व्यासशिष्यः, जी स्वामी चरण। व्यासशिष्यः वर्तते न वा? सन्ति स्वामी चरण। कति आसीन् भविभट्ट जी? जी स्वामी जी। बादरायणस्य महर्षि कति शिष्याः अभवन्? न जानामि स्वामी जी। पैलः, सुमन्तुः, जैमिनिः, वैशम्पायनः। जी चत्वारः। याज्ञवल्क्यः। चतुर्षु स्वशिष्यः शिष्यमतम् अपि अत्र उपस्थाप्यते। ज्योतिषी भावात् जैमिनिर्मन्यते यत् मध्वादिविद्यासु देवानाम् अधिकारः नास्ति। तो तत्र मैवं वक्तव्यं यत् देवानाम् अप्यधिकारः विग्रहवत्वे सत्यपि अधिकारः विग्रह वत्वाभावेऽपि अधिकारः तत् सर्वत्र अधिकारः नास्ति। यथा निषादराजः स्थापत्ययागे निषादराजस्य अधिकारः ब्राह्मणादीनां नास्ति। वाजपेयी अश्वमेधे वा राजसूये क्षत्रियाणाम् एव अधिकारः ब्राह्मणानां नास्ति। और तथैव बारहस्पत्यसवे ब्राह्मणानाम् एव अधिकारः क्षत्रियादीनां नास्ति। एवम् अर्थित्वभेदात् सर्वेषां तत्र अधिकारः देवानां सर्वत्र अधिकारः इति न सिद्ध्यति। पुरा तु प्रथमे पक्षे अधिकार एव नास्ति इति कृतम् इति प्रतिज्ञापितं। तत्र अधिकारवैकल्यं तत्र निराकृतं। तदनन्तरं क्वचित् अधिकारः वर्तते, सर्वत्र एव नास्ति इति स्थापितं। तत्र ब्रह्मा तेषां शब्दस्य नित्यत्वादिविषये अत्र इदानीं काचित्सु तु अधिकारः काचित्सु उपासनासु विद्यादिषु अधिकारः नैव सम्भवति इत्यस्य कृते मध्वादिषु अनधिकारः असम्भवात् इति जैमिनिमतम् अत्र उपन्यस्तम्। अत्र पूर्वपक्षः ननु मधुविद्यायां मध्वाश्रितान् अमृतविशेषान् उपजीवताम् वसुवादीनाम् अन्तर्यामिणः उपासनानि विधीयन्ते न तु वसुवादीनाम् एव। अत्र किं पूर्वपक्षः कथयति यदि पूर्वमेव देवताभावं प्राप्तानां वसुवादीनां पुनः तस्मिन् मधुविद्यायाम् अधिकारः कथं स्यात्? तो तत्र देवतानां मधुवादिषु अधिकारः न सम्भवति। अस्य समाधानं तत्र वसुवादीनां मधुवाश्रितान् अमृतविशेषान् उपजीवतां वसुवादीनां
अंतर्यामिणः उपासनानि विधीयन्ते न तु वसुवादीनाम् एव। तत्र वसु इत्यादि रूपेण अंतर्यामिणः एव उपासना क्रियते, न तु वसुवादीनां पृथक्तया। आग्रे पठ्यते य एतामेव ब्रह्मोपनिषदं वेद इति ब्रह्मविद्यात्वेन उपसंहारदर्शनात्। तस्य ब्रह्मविद्यायाम् अग्रे पठ्यताम्। टीकायां स्वामिचरण ब्रह्मविद्यायां च न स्वात्मनोऽपि ब्रह्मभावो दोषः। सर्वास्वपि ब्रह्म तत्र ब्रह्मविद्यात्वेन उपसंहारदर्शनात् तत्र य एतामेव ब्रह्मोपनिषदं वेद, तत्र उपनिषद ब्रह्मविद्यायाः अन्यत्रापि छान्दोग्ये लिखितं। छान्दोग्यभाषे स्वात्मा भेदेन अभ्युपगच्छन्तः सन्तः। ब्रह्मविद्यायाः सति स्वात्मा भेदेन अभ्युपगमः अपि तत्र भङ्ग्या भवत्येव। सर्वास्वपि ब्रह्मविद्यासु अहं ब्रह्मास्मीति अनुसन्धान सम्प्रतिपत्तेः। अत्र केचन अत्र बहु वर्तते कि सर्वत्र उपनिषदोक्त उपासनासु अहम् अहङ्ग्रहोपासना एव वर्तते, प्रतीकोपासना वा अन्य प्रकार उपासना अपि वा स्यात्। यतोहि अहं ब्रह्मास्मीति इत्यत्र तु अनुसन्धानम् अस्य स्वात्मा भेदेन अभ्युपगमः तत् केवलम् अहङ्ग्रहोपासनायामेव भवितुमर्हति। अत्र सर्वासु ब्रह्मविद्यासु अहं ब्रह्मास्मि इत्यनुसन्धान सम्प्रतिपत्तेः इति अस्मिन् विषये किमपि वक्तव्यं भवता रामचन्द्र महाभागेन? आचार्य भवद्भिरेव वक्तव्यं किमपि। तप्पय्य दीक्षित महाभागेन एवं प्रतिज्ञातं यद्यपि ब्रह्मविद्यायां च न स्वात्मनोऽपि ब्रह्मभावो दोषः। सर्वासु अपि ब्रह्मविद्यासु अहं ब्रह्मास्मि इति अनुसन्धान सम्प्रतिपत्तेः। स्वात्मा भेदेन सर्वापि ब्रह्मविद्यासु आहत्य उपनिषत्सु षष्ठधिका भवन्ति, त्रिंशत् वा ब्रह्मविद्याः। तासु स्वात्माभेदेन अभ्युपगमः इति पर्यवसानं न भवति। तत् उद्गीतादौ आदित्ये उद्गीत इति रीत्या अपि आदित्यमण्डले उद्गीत उपासनायां यद्वा किम् अव्यक्तप्रक्रियायाम् अथवा अन्यत्र दहरोपासनायां तत्रापि स्वात्माभेदेन सर्वत्र पर्यवसेयत्वं न भवति। नापि वस्वादीनां सताम्। अत्र वसु इति पदेन येषां मते अर्थात् सिद्धान्ति मते यो मन्ये इति जैमिनी इति वचनेन पूर्वपक्ष एव अत्र उपन्यस्तम्। ब्रह्मभावो दोषः न ब्रह्मभावो दोषः नापि वस्वादीनां सतां वस्वादि प्राप्तव्यफलत्वभावो दोषः। यतो हि वस्वादिपदेन वस्वादीनाम् अन्तर्यामिणः अंतर्यामी अत्र अंतर्यामिणम् अभिप्रयन् वस्वादि इति पदं प्रयुक्तम्। सत्यम्। तो यदि वसुः एव फलं वसुत्वम् एव फलं स्यात् तर्हि तत् पृष्ठपेषणं स्यात्। स्वयं वसुः देवभावं प्राप्तानां मधुविद्यादिभिः पुनः वसुभावस्य कृते तेषाम् अर्थित्वं कथं सिद्ध्येत? प्रयोजनमेव नास्ति। सर्वासु ब्रह्मविद्यासु अहं ब्रह्मास्मि इति अनुसन्धान सम्प्रतिपत्तेः। अत्र केचन अतीव व्युत्पन्नः स्यात् चेत् पदवाक्यादिषु तेनैव एवं स्थापयितुं शक्यते यत् सर्वत्र ब्रह्मविद्यानां महावाक्यार्थे एव अनुसन्धानम्। ततः तु तत्र सदैव सौम्येदमग्रासीद् एकमेवाद्वितीयम् इति श्रुत्यनुसारेण ब्रह्मणा एव स्वरूपं सर्वात्मकं मिथ्यात्वेन गृह्यमाणं सत्यत्वेन वा गृह्यमाणम्। अतः ब्रह्मणा एव तत्र सर्वत्र विद्यमानत्वात् यत् पारमार्थिकी तत्र उपस्थितिः आत्मनः स ब्रह्मरूपिणी एव स्यात् इति कृत्वा तत्र ब्रह्मभावः एव तत्र सर्वत्र अनुस्यूतः। तत्त्वमस्यादिवाक्यजन्यबोधानन्तरम् विशिष्टाद्वैतिनस्तु
अंतर्यामिनं ते ब्रह्मत्वेन हाँ, स्वीकुर्वन्ति। प्रभत्वेन स्वीकुर्वन्ति किं भूयः अहं ब्रह्मास्मीति महावाक्यानाम् अविच्छिन्न तैलधारावत् चित्तैकाग्र्यं तत्र भवति प्रयोजनम् सत्यं महावाक्यादीनां तत्र पदद्वय भागत्यागलक्षणया और किं भवति ब्रह्मात्मैक्ये तात्पर्यम् इति नैव स्वीक्रियते तेभ्यः। सत्यं सत्यं वृंदावने एवं बहुकाल पूर्वं केचन अण्णङ्गराचार्यः प्रतिवाद भयंकर अण्णङ्गराचार्य इति नामधेयः अतीव धुरन्धराः विद्वांसः आसन्। तेषां कश्चित् सत्सङ्गः जातः, तेभ्यः क्वचित् लिखितम् यत् अहं ब्रह्मास्मि इत्यादीनां महावाक्यानां केवलं भगवती अखण्ड अविच्छिन्न तैलधारावत् चित्तैकाग्र्यम् एव तस्य प्रयोजनं वर्तते। तत्र पदद्वय तत्र उपाधि उभयत्र पदद्वय भागत्यागलक्षणया ब्रह्मात्मैक्ये अस्य तात्पर्यम् अस्ति। तर्हि अहं पदार्थ सामानाधिकरण्येन तैलाधारावदच्छिन्न ध्यानमेव कुतः कर्तुं शक्यते? न ध्यानं तु शक्यते। अन्य तत्र अन्य हा, व्यधिकरणे सति एवं सम्भवति। एवं तर्हि व्यधिकरणं तु नास्ति, अहं ब्रह्मास्मि सामानाधिकरणे पदद्वयम् अस्ति इति तत्र यथा कथञ्चित् समन्वितं स्यात् अपि वस्तुतः तात्पर्यार्थं तत्रैव गन्तुं शक्यते आचार्य। नापि वस्वादीनां सतां वस्वादी प्राप्तव्यफलत्वाभावो दोषः। वस्वादीनां वसुवादि प्राप्तव्यफल तत्र यदि वसुपदेन अन्तर्यामी इति स्वीक्रियते तर्हि तु वस्त्येव वसुवादीनां तत्र ये केवलं देवताभावं प्राप्ताः ते देवताभावम् उद्दिश्य देवताभावम् अपेक्ष्य अन्तर्यामिणः सूक्ष्मतमत्वं व्यापकतमत्वं भवति। अतः एव वसुवादीनामपि मध्वादिषु मध्वादिविद्यासु मधुविद्यासु अधिकारः वर्तते। अग्रे पठ्यतां शिवं मणिजी। इह जन्मनि पुत्रादिमतां जन्मान्तरेऽपि जन्मान्तरेऽपि पुत्रादयः सन्ति इत्या इत्यांश आशंसनम् आशंसनवत् आसंसनम् आसंसनवत् इह कल्पे वस्वादीनाम् एव सतां कल्पान्तरेऽपि वसुत्वादिकम् अस्तु इति आशंसनोपपत्तेः। ये आशंसन द्वितीयः अस्य वसुवादीनाम् अनुष्ठाने मधुविद्यायाम् अधिकारस्य समर्थने द्वितीया युक्तिः दीयते। यथा इह जन्मनि भवति कर्मकाण्ड अनुष्ठानादौ मम सकुटुम्बस्य इह जन्मनि जन्मान्तरे वा ऐहिकामुष्मिक फलप्राप्त्यर्थं चतुर्विध पुरुषार्थ फलप्राप्त्यर्थम् इत्यादि संकल्पवाक्यं वर्तते। तो यद्यपि स्वतः अस्मिन् जन्मनि ते सन्ति एव पुत्रिणः और धनधान्यादिवन्तः, तो तथापि अग्रिमे जन्मनि जन्मान्तरेऽपि तेषां पुत्रादयः सन्तु इति आशंसनवत् इहापि कल्पे वसवः वसुवादीनामेव सतां कल्पान्तरेऽपि वयं वसवः स्याम् इति मनसि निधाय तेषामपि उपासनादौ प्रवृत्तिः स्यात् चेत् का हानिः? वसुवादीनामेव उपास्यत्वेऽपि न दोषः। भूमविद्यामध्यगतायां प्राणविद्यायां स्वस्य सोपास्यत्वसम्प्रतिपत्त्या तद्वदेव वस्वादीनामेव भावी वसुत्वादिप्रेप्सया वस्वाद्युपासनोपपत्तेरिति चेत् उच्यते। एवं पूर्वपक्षी मन्यते वसूनाम् एवैको भूत्वा इत्यादिषु मधुविद्योपासकानां न वस्वादिभावः फलमुच्यते, किन्तु वस्वादिस्थानप्राप्तिपूर्वकं तत्तद्भोगसाम्यं यथा अस्मद्भ्रातॄणां लौकिकोक्तौ अस्मद्भ्रातॄणां मध्ये त्वमेकः इति लौकिकोक्तो भ्रातृभिर्भोग साम्यम्। भवान् अस्मत्सु भ्रातृषु बहुषु भ्रातृषु भवान् अस्मदृश एव तत्र भवति भ्रातृभिर्भोग साम्यम्। तद्वद् वसूनां स्वादिभावः अत्र न अभिप्रेतम्, किन्तु वसूनां समान ऐश्वर्य भोग इत्यादिकं तत्र प्रोक्तम्।
अन्यथा जी अन्यथा मधुविद्योपासकानां प्रायणान् प्रायणानन्तरं वस्वादिभाव प्राप्तौ अष्टौ वशव एकादश रुद्रा इत्यादि श्रुतिसिद्ध वस्वादि संख्यातिरेक प्रसंगात् दृष्टञ्च वैष्णवं वामनं मालभेत वस्वादि संख्या स्पर्धमानं। अष्टौ वसवा एकादश रुद्रा इत्युक्ते यदि एकः मधुविद्याम् उपास्य पुनः वसुभावं प्राप्तः तर्हि वसवः नव संख्याका भविष्यन्ति। जी तो तत्र अष्टौ वसव इत्यादि श्रुतिसिद्ध वसु आदि संख्यातिरेक प्रसंगात् अपि वसूनां ब्रह्म विद्यायाम् अधिकारः न विद्यते इति जी इति दृष्टञ्च वैष्णवं वामनमालभेत स्पर्धमान इति विधिशेषस्य विष्णुरेव भूत्वा इमान् लोकान् अभिजयति इति अर्थवादस्य विष्णुवज्जेतृत्वमात्रपरत्वम्। एवञ्च यथा क्रतुः अस्मिन् लोके पुरुषो भवति तथेतः प्रेत्य भवति इति तत्क्रतुन्यायेन एतदेव अमृतं दृष्ट्वा तृप्यति इत्युक्तया वस्वादिभोगसाम्यप्राप्तेः उक्तरूप अमृतभोक्तृवस्वाद्युपासनफलत्वस्यैव वक्तव्यत्वाद् वस्वादय एव अत्र उपास्याः। ब्रह्मोपनिषदम् इति तु वेदोपनिषदम् इति व्याख्येयम्। न च एवमपि प्राणविद्योक्तन्यायेन वस्वादीनां तदुपासनायाम् अधिकारः स्यादिति वाच्यम्। तदुपासनया तद्भोगसाम्यप्राप्तेः द्वारत्वस्य औत्सर्गिकत्वेन वस्वादिषु प्रीणनीयत्व कर्तृकर्मभाव विरोधापत्तेः न हि स्वयमेव स्वात्मानं प्रीणयित्वा प्रीतात् स्वात्मफलं तस्मात् लभत फलं इत्यस्ति लभत संभवः। इति संभवः। जी प्राणविद्या प्राणविद्या तु परमेश्वर द्वारयैव फललाभः। तत्र प्राणविद्या यद्यपि तत्र प्राणविद्या मधुविद्यादिवत् प्रत्यक्षं तत्र आसमन्तात् न भवति। प्राणविद्या भूमा विद्यायाः कश्चित् भागविशेषः वर्तते। प्राणविद्यायाः अपि स्वतन्त्रोपास्ति तत्र प्रसङ्गः प्राणविद्यायामपि नैवायाति। तद्वत् मधुविद्यायाः स्वातन्त्र्येण अत्र यत्किमपि प्रोक्तं वसुभावः वस्वादित्वं प्राप्तम् इत्यादिवत् तत्र स्वातन्त्र्येण वर्तते। प्राणविद्यया तु परमेश्वर प्रीति द्वारा एव फललाभः। प्राणविद्यामुपास्य परमेश्वर अर्थात् भूमा इति पदनिर्दिष्टः परमेश्वरः प्राणविद्यायाः विद्यया प्राणः अन्नं प्राणः सुखं भूमा सुखं अस्य ये कति सन्ति तत्र विद्यायां प्राणविद्यामात्रम् उपास्य परमेश्वर प्रीणाति। प्रसन्ने परमेश्वरे स तु भूमा पदं प्रापयति इत्येवस्य अर्थः। तु तद्वदत्र न ऊहनीयम्। वसुवादित्यं प्राप्तम् इत्यस्य वसुवादीनां यो भोग तद्वत्तं प्राप्तं। तत्र अपर वसुभावं तत्र नवमः वसुर्भवति इति न प्रोक्तं, किन्तु वसूनां तुल्यं यत् ऐश्वर्यं भोगादिकं भवति तत् प्राप्नोति। जी अतएव प्राग वस्वादिदेवतानामेव उपास्यत्वात् प्राप्यत्वाच्च इत्यत्र वस्वादीनामेव प्राप्यत्वम् उक्तं न तु वसुत्वादीनां। कर्तृकर्मभाव विरोधः अत्र प्रीणयित्री-प्रीणनीयभावो विवक्षितः। ज्योतिषि भावाच्च उपरि प्रोक्तं प्रीणयित्र प्रीणनीय भाव भेदाभावात् न हि कश्चित् स्वयमेव स्वात्मानं प्रीणयित्वा प्रीतासु
स्वस्मात् फलं लभत। अतएव प्रीणयित्र प्रीणनीय भावो विवक्षितः। तो कर्तृकार्म भाव विरोधे सति अपि तत्र वसु इति पदेन वसुतुल्यम् ऐश्वर्यं यदि गृह्णीयात् चेत् वसुपदेन यदि अंतर्यामी इति अंतर्यामिणः ग्रहणं भवति इति स्वीकुर्यात् चेत् तर्हि न कापि बाधा। तो एतावता पूर्वपक्षः। जी। तो बसवा प्राप्य संभवा च तत्र बसवादीनाम् अनधिकारं जैमिनिर्मन्यते ज्योतिषी भावात् च भावाच्च। तम देवा ज्योतिषां ज्योतिषां ज्योतिरायुर्होपासते मृतम् इति ज्योतिषी परब्रह्मणि देवानां साधारण्येन प्राप्तत्वेपि अधिकार भाववचनात् अन्यत्र मध्वादि उपासने अनधिकारो न्याय सिद्धो अवगम्यते। तो एवं नियमयितुं न शक्यते। यदि मध्वादिषु अनधिकारः तत्र क्वापि अधिकारः न स्यात्। तत्र अन्यत्र अधिकारः वर्तते। तद्यो देवानां प्रत्यबुद्धता स एव तदभवत्। तथा ऋषीणां तथा मनुष्याणाम् इत्यादि रीत्या देवादीनाम् अधिकारः वर्तते। ज्योतिरित्यादिषु ज्योतिषि भावात् च ज्योतिषि भावात् च तम देवा ज्योतिषी अस्मिन् अधिकारः इति वाक्यशेषः सूत्रशेषः। जी। तम देवा ज्योतिषां ज्योतिराहुरुपासते अमृतम्। अग्रे पठ्यताम्। उपासते मृतम् इति ज्योतिषी परब्रह्मणि देवानां साधारण्येन प्राप्तत्वेपि अधिकारभाववचनात् अन्यत्र मध्वादि उपासने अनधिकारो न्यायसिद्धो अवगम्यते। तो ये भावं तो स्वमतम् एतावता पूर्वपक्षः आसीत्। मध्वादिषु अनधिकारः असंभवात् अनधिकार असंभवादिति जैमिनिमतं। तदनन्तरं द्वितीयं किमासीत्? ज्योतिषभावात् च तत्र ज्योतिषभावात् च इति चकारेण परब्रह्मणः देवानां यद्यपि मध्वादि उपासने अनधिकारः तथापि ज्योतिषां ज्योतिराव उपासते इति ज्योतिषी परब्रह्मणि देवानां साधारण्येन प्राप्तेपि वचनं लिखितम्। ज्योतिषि भावाच्च ज्योतिषि भाव अर्थात तत्र असंभवात् इति लिखितम्। अत्र ज्योतिषी ज्योतिषां ज्योतिः इति उपासनायां देवानाम् अपि अधिकारः। मधुविद्यासु इति ननु मधुविद्यायां मधुवाश्रितान् अमृत विशेषान् उपजीवतां वस्वादि अच्छान्तर्यामि पठितम् अस्माभिः। अस्य किञ्चित् शिवार्गमणि दीपिका पठ्यते। जी। पूर्वपक्षस्य एकं ये लघुमानं सूत्रं वर्तते। मुक्त्यर्थित्वाद्यधिकार विशेषण साधारण्येन ब्रह्मोपासनेषु मनुष्याणाम् इव देवानाम् अधिकारित्वेन प्राप्तत्वेपि इत्यर्थः। अनेन तद्देवा ज्योतिषां ज्योतिः इत्यस्य अर्थवत्वाय परिसंख्यापरत्वम् अभ्युपगन्तव्यं चेद्देवा एव तद्ब्रह्मोपासत इति परिसंख्यापरत्वम् अस्तु इति शंका निरस्ता। अर्थित्वादि साधारण्येन तद्यो यो देवानां प्रत्यबुध्यत स एव तद्भवत् तथा ऋषीणां तथा मनुष्याणाम् इति ब्रह्मविद्याधिकारितया परिसंख्यानस्य अशक्यत्वात् देवास्तद्ब्रह्मैव उपासत इत्येव परिसंख्या अभ्युपेतव्य इति भावः। तद्ब्रह्मो चेत् देवा एव तद्ब्रह्मोपासति परिसंख्या परत्वम् अस्ति इति शंका निरस्ता। जी। ये शांतोदांत उपरतः तितिक्षुर विद्वान् श्रद्धावित्तो भूत्वा आत्मन्येव आत्मानम् अनुपश्येत
अनुपश्येत इत्यत्र अस्यापि किम् उपासना भवति यद्वा केवलं ज्ञानमात्रम्? शर्मा जी। आचार्य तत्र ज्ञानमात्रमपि स्यात्, ज्ञानादेव तु कैवल्यम् ऋते ज्ञानान्न मुक्तिः। अतः साक्षात्कार रूपता एव उपासना तत्र निधिध्यासन रूपा काचित् वक्तुं शक्यते, किन्तु मुख्यं तु तत्र आत्मस्वरूपावगतिरेव तत्र अस्ति। आत्मनि अत्र अतएव अन्तर्यामित्वेन तत्र तैः उच्यते यत् विशिष्टाद्वैतिभिः यत् अहं ब्रह्मास्मि इत्यस्य अर्थः उपासना रूपः, तर्हि निधिध्यासन रूपतायां तत्र तेषां पर्यवसानं क्रियते वाक्यार्थबोधस्य। निधिध्यासनम् एव तत्र किन्तु पार्यान्तक निधिध्यासनमुखेन तत्र महावाक्यस्य वरम् एवं विधो अर्थः प्रासङ्गिकः स्यात्, किन्तु तत्र यूपाहवनीयादिवत् आदित्यो यूपः आस्यमाहवनीयम् इत्यादिवत् महावाक्यानाम् अर्थः तत्र महावाक्यानाम् अर्धान्तरे अर्धविभ्रमे सति एव मननं निधिध्यासनम् अपेक्ष्यते। सत्यं भूते ब्रह्मणि भूते सिद्धे वस्तुनि उपासनया किं कर्तुं शक्यते, न किमपि अधिकम् अतिशयं न आदातुं शक्यते। अतः अज्ञाननिवृत्तिरेव तत्र केवलम्। एवं च यथा क्रतुरस्मिन् लोके भवति यथा क्रतुन्यायः पुनः आगतः। इतः अग्रे पठ्यताम्। ये एतावता अस्माभिः पठितम् एव। दृष्टं च वैष्णवं वामनमालभेत स्पर्धमान इति विधिशेषस्य विष्णुरेव भूत्वा इमान् लोकान् अभिजयति इति अर्थवादस्य विष्णुवत् जेतृत्वमात्रपरत्वम्। एवं च यथा क्रतुरस्मिन् लोके भवति तथेतः प्रीत्य भवति इति तत्क्रतुन्यायेन एते देवामृतं दृष्ट्वा तृप्यति इति उक्त्वा ये नवा देवा अश्नन्ति यस्य पूर्वार्धम् एवं वर्तते। वसुवादि भोग साम्य प्राप्तेरुक्तरूपामृत भोक्तृत्व वसुवादि उपासना फलत्वस्य एव वक्तव्यत्वात् वसुवादय एव अत्र उपास्याः ब्रह्मोपनिषदम् इति तु वेदोपनिषदम् इति व्याख्येयम्। एवम् अपि प्राणविद्योक्तन्यायेन वसुवादीनां यदुपासनायाम् अधिकारः स्यात् इति वाच्यम्। यद्वा सिद्धान्ततस्तु वसुवादीनाम् अपि सिद्धान्तेषु अधिकारः वर्तते इति एतावता पूर्वपक्षः। ज्योतिषी भावाच साधारण्येन प्राप्तत्वेपि मुक्त्यर्थित्वादि अधिकारी विशेषः। इतः अग्रे पठ्यताम्। विशेष साधारभूतं ध्वनिः नायति। मौननी सम्यक् श्रूयते सर्वेभ्यः? श्रूयते स्वामिनः। मुक्त्यर्थित्वादि अधिकारी विशेषण साधारणीयन ब्रह्मोपासनेषु मनुष्याणामिव देवानाम् अधिकारित्वेन प्राप्तत्वे अपि इत्यर्थः। अनेन तद्देवा ज्योतिषां ज्योतिरित्यस्य अर्थवत्वाय परिसंख्यापरत्वम् अभ्युपगन्तव्यं चेत् देवा एव तद्ब्रह्मोपासत इति परिसंख्यापरत्वम् अस्तु इति शङ्का निरस्ता। अर्थित्वादि साधारण्येन तद् यो देवानां प्रत्यबुद्धत स एव तदभवत् तथा ऋषीणां तथा मनुष्याणाम् इति। छान तस्मिन् बृहदारण्यके सर्वादि प्रथमे ब्राह्मणे द्वितीये ब्राह्मणे एवम् उक्तम्। स आत्मानमेवावीत अहं ब्रह्मास्मि इति अधकस्मान्नु विभेमीति द्वितीयाद्वै भयं भवति। तो देवादिषु मनुष्येषु ऋषिषु यः एवम् आत्मानं ज्ञातवान् स ब्रह्मैवोपासत इत्येव परिसंख्या अभ्युपेतव्य इति भावः। तत्र तत्र तु स्वात्मा भेदेन अभ्युपगमः भवति। तेन ब्रह्म विद्यायाम् अधिकारः। विद्या नाम ये विद्या इति पदं कथं भाष्यते? विद्या इति श्रद्धा वित्ते किं तपः श्रद्धे ये उपसत्यरण्ये शान्ता विद्वांसः वैक्षचर्यं जरन्तः तेषामसो विरजो ब्रह्मलोको नयेषु जिह्मम् अमृतं न माया। विद्या उपनिषद ब्रह्म विद्या एवं भगवत् श्रद्धा नाम उपनिषद ब्रह्म विद्या। तत्र उपनिषद ब्रह्म विद्या उपासना एकान्ततः उपासना परा। यत्र ज्ञानोपासना समुच्चयः
अभीष्टं तत्र ब्रह्मविद्यायाम् अधिकारित्वं केवलं तत्र ब्रह्मविद्याधिकारितया तत् परिसंख्यानस्य परिसंख्यानं ऋषीन् व्यावृत्य मनुष्यान् व्यावृत्य यो यो देवानामेवं प्रत्यबुध्यत स तत्तत् अभवत्। येन केनापि महावाक्यार्थम् अधिगतं देवादिषु स एवम् अभवत्। अनेनैव देवानां देवादीनाम् अधिकारस्तु न सिद्ध्यति वा? न सिद्ध्यति स्म। न सिद्ध्यति। अत्र प्रसङ्गः वर्तते उपासनायाः। देवास्मिन् यथा कर्मसु भवति कर्मस्वधिकारः, उपासनया बलवत्तरं विद्या वीर्यवत्तरं भवति। तो तत्र कर्म समुचित उपासनया कर्मफलं वीर्यवत्तरं भवति, अधिकम् एव भवति। और कर्मोपास्ति कर्म तत्र उपासना समुचित ज्ञान पूर्वकम् उपासनया भवति उपासनाफलम् अधिकम् उपासनाफलं भवति निश्चप्रजम्। किंतु केवलम् अंतःकरणशुद्ध्यर्थम् और चित्त एकाग्रता संपादनाय ज्ञानार्थं या उपासना क्रियते तत्र उपासनायाः एव तत्र किं भवति, उपासनायाः केवलं तत्र साक्षात् परम्परया समर्पकत्वात् उपासनायाः एव ब्रह्मविद्या तत्र अधिकारः न भवति। प्रत्यबुध्यत इति पदेन यो यो देवानां प्रत्यबुध्यत स एव तत्तदभवत्। तथा ऋषीणां तथा मनुष्याणाम् इति देवेषु मनुष्याणां परिसंख्यानरीत्या मनुष्यान् ऋषीन् व्यावृत्य देवेषु येन यथा प्रत्यबुध्यत तत्र प्रत्यबुध्यत इति पदेन यः एवम् अभ्युपासितवान् एवं येन उपासिता इति अर्थस्तु न भवति वा? न भवति। भावं दो यद्यपि यत्र ये सिद्धान्तस्य सिद्धान्त अग्रे 33तमे सूत्रे भविष्यति। भावं तु बादरायणो अस्ति। एतावता जैमिनेः और तद जैमिनेः वशंवादीनां मतम् उपन्यस्य देवादीनाम् अपि अधिकारः देवानाम् अनधिकारः इति स्थापितम्। जी। तो तत्र केवलं सर्वत्र विद्यासु सर्वासु विद्यासु येषाम् अनधिकारः इति वक्तुं न शक्यते। काचित्सु विद्यासु भवति काचित्सु न भवति इति पूर्वपक्षेण व्यवस्थापितम्। इदानीम् उच्यते भावं तु बादरायणो अस्ति। उपासनायाम् अधिकारः वर्तते, अस्ति हि निश्चयेन। तो इदानीं सिद्धान्तितं मधुविद्यादिषु अपि वसुवादीनाम् अधिकारभावं बादरायणो मन्यते। अस्ति हि वसुवादीनां सतां वसु अवस्थ ब्रह्मण उपास्यत्व संभवः। जी। अस्मिन् अहं रुद्रेभिर्वसुभिश्चरामि। अत्र अस्मिन् विभक्तिः का वर्तते? रामसलायिमावहः सन्ति निर्गता रुद्रेभिः वसुभिः सन्ति स्वामीजी। अहम रुद्रेभिर्वसुभिश्चरामि अहम आदित्यैरुत विश्वदेवैः। बहिर्निर्गता अत्रैव सन्ति स्वामित्रः। तत्र काचित् किञ्चित् अन्तर्जालीय म्यूट् कृतं म्यूट्। जी। तत्र रुद्रेभिर्वसुभिश्चरामि इत्यत्र रुद्रेभिः चरामि इति आत्मनेपदं वर्तते। तो एवं अर्थस्तु एवं प्रतिभाति अहम रुद्रादिरूपेण स्वयं रुद्रादिरूपं रूपेण स्वयं व्यवहरामि चरामि। चरामि इत्यपि आत्मनेपदम् एव वर्तते। गर्गमावहः अहम रुद्रेभिर्वसुभिश्चरामि। अत्र ये विभक्तिः का विभक्तिः वर्तते? एक वचनमेव स्वामी पद उत्तम पुरुष है। रुद्रेभिः वसुभिश्चरामि अहम आदित्यैरुत विश्वदेवैः। ये तृतीया विभक्तिः वर्तते यद्वा कर्णे तृतीया स्वामी पद। तृतीया कस्मिन् अर्थे भविष्यति?
साहित्ये तैः सह इति अच्छा अच्छा अच्छा। जी। येषां रूपेण एतान् अहं प्रेरयामि चारयामि स्वस्वव्यापारे स्थापयामि इति वा अर्थः जी समीचीनं भविष्यति। जी जी स्वामिपाद जी चरामि इति अन्तर्भावितेन अर्थः प्रेरयामि विनियोजयामि इति एवं। जी जी स्वामिपाद। अच्छा, अग्रे अथवा पृच्छतु। स्वामिपाद तत् क्वचित् विचरति इति अर्थः स्वामिपाद विहारं तत् अकर्मकः इति। विषविश्चरामि तत्र चर अकर्मकः गतिभक्षण और जी गत्यर्थम् अपि भवति। जी सानन्दं प्रवर्ते इति इत्यपि अर्थः स्वामिपाद अकर्मक धातु। सानन्दं तत्र केनापि अन्येन केनापि अप्रेरितः स्वातन्त्र्येणैव जी येषां जी रूपं येषां रूपेण अहं चरामि। जी जी हाँ सानन्दं प्रवर्तयति। कल्पान्तर इति अयमाशयः। भावं तु बादरायणो अस्ति। बादरायणमते मधुविद्यादिषु अपि वसुवादीनाम् अधिकारभावं बादरायणो मन्यते। अस्ति हि वसुवादीनां सतां वसु अवस्थ ब्राह्मण उपास्यत्व संभवः। तत्र अन्तर्यामितया प्रविष्टे वसु कुद्दालादिषु अपि विश्वरूपस्य उपासनायाः साफल्यं भवति। लोके प्रसिद्धं पञ्चदशीकारमते। तो तद्वत् वसुवादिरूपेण स्थितस्य ब्रह्मणः उपास्यत्वं तत्र उपास्य ब्रह्म एव वसुवादि रूपं धृत्वा यद्वर्तते तेषाम् उपासनायाम् अस्ति एव देवानाम् अधिकारः। कल्पान्तरे वसुत्वादेः प्राप्यत्वसम्भवश्च। हि कल्पान्तरेऽपि यदा अस्मिन् वसूनां योगविजि अष्टवसूनां विधानानि ज्ञायन्ते। नहीं स्वामी जाना। इदानीं छात्राः अमरकोशः यत्किमपि न पठन्ति। कौमुदी अष्टवसूनां विधानानि गूगल सर्च क्रियतां गूगल क्रियताम्। जी धरा ध्रुव सोम अनिल अनल आप प्रत्युष प्रभास। अनल प्रत्यूष प्रभासः। धरा ध्रुव सोम अनिल अनल धरा आप ध्रुव सोम अनल अनिल प्रत्यूष प्रभासः आप इति अष्टौ वसवः। येषां रूपेण ब्रह्मणः एव उपास्यत्वं भवति। कल्पान्ते यतो हि एभ्यः कथम् उपास्यते। इदानीं वयं वसुभावं प्राप्ताः। कल्पान्तरेपि वयं वसुभावम् एव अस्माकं वसुभाव एव स्यात् इति कामनया वसवः अपि उपासनां कुर्वन्ति मधुविद्याम् उपासते। ये महर्षि बादरायणमतम्। कार्यकारण उभयावस्थं ब्रह्म अत्र समुपास्यम्। असौ आदित्यो देवमधु इत्यादि आरभ्य आदित्य वसु आदीनाम् आदि नामरूपकृत्य युक्त कार्यविशेषावस्थं ब्रह्म उपास्यम् उपदिश्यते। अथ तद ऊर्ध्वम् उदेति अनेनैव उदेता नास्तमेता इत्यादि नामरूपाणाम् इत्यादि नामरूपकृत्य रहित सूक्ष्म आदित्यांतरात्मतया अवस्थितं कारणावस्थं ब्रह्मोपास्यम् उपदिश्यते। तदुभयावस्थ ब्रह्मोपासना फलं कल्पान्तरे वसुवादित्वम्। उभयाधिकारावसाने ब्रह्म प्राप्तिश्च तत्र स य एतदेवमृतं वेद और वसूनामेव एको भूत्वा अग्निनैव मुखेन एतदेव अमृतं दृष्ट्वा तृप्यति। ये वसुवादित्य रूपं फलम् अस्य भवति। यदा लौकिकेषु अपि प्रसिद्धं मम इह जन्मनि जन्मान्तरे वा मम सकुटुम्बस्य इह जन्मनि जन्मान्तरे वा पुत्र पौत्रादि अभिविद्यर्थं इह जन्मनि पुत्रा पुत्रपौत्रादीनि सन्ति एव। अग्रिमेऽपि जन्मनि मे पुत्राः पौत्रा वा स्युः धनधान्यादिकं स्युः इति मनसि निधाय तैः तेषामपि अर्थित्वं
तेषु विद्यमानेषु पुत्रपौत्र धनवित्तादिषु विद्यमानेषु सतसु अग्रिमे जन्मभि अपि मम एवमेव भूयात् इति कृत्वा येषां वर्तित्वेपि न दोषः। एवमेव वसूनामपि स्यात् मध्वादिषु अधिकारः तत्र न कापि हानिः। अस्य अग्रे अध्येष्यामः विवरणम् अस्य किं नाम शिवार्गमणिदीपिकां श्वः अध्येष्यामः। अच्छा जी, तो अथ इदानीं शक्तिस्वरूपज्ञानाय चेष्टितव्यम्, अन्यथा जीवनस्य वैयर्थ्यं स्यात् इति तत्त्वं प्रकाशरूपेण सर्वान् प्रति शिक्षयन् मातृस्तुतिं प्रस्तौते। यः चेदवेदी न तत्सत्यमस्ति न चेदिहा वेदी न महती विनष्टिः। एवम् औपनिषत् सिद्धान्तम् अनूदितम् आगम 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 रीत्या एनमेव सिद्धान्तं प्रतिपादयन् भगवतीं स्तौति महाकविः। ये विदन्ति विन्दन्ति इति पदमपि, ये विन्दन्ति इति युक्ते कश्चित् छन्दोभङ्गः भवति किं गर्गमहाभागा? ये विदन्ति तव रूपमीदृशं ये विन्दन्ति तव रूपमीदृशम्, अथ विन्दन्ति इति इत्यत्र छन्दोभङ्गः जायते। विदन्ति तेव समीचीनं। समीचीनं। नहीं, विदन्ति इति क्या विद लाभे तो नास्ति, विन्दन्ति इति लाभार्थः। विदुली लाभः विदुलिरि ज्ञाने ज्ञाने विदन्ति तो विदन्ति विन्दन्ति ज्ञानार्थमपि भवति विद् तत्र धातूनाम् अनेकार्थत्वात्। ये विदन्ति तव ईदृशं रूपं ये जानन्ति यद्वा प्रतिपिपित् सन्ति ज्ञातुम् इच्छन्ति। ये च नित्यकृततल्लयोद्यमाः ये च नित्य तत् तस्मिन् लयार्थम् उद्यमं कुर्वन्ति तेषां प्रति सुधामयः। ये ज्ञातुम् अविदित्वा एव अनुस्थातुम् इच्छन्ति ये च लयार्थम् उद्यमं न कुर्वन्ति तेषां कृते विषमयश्च। विषमयश्च इत्यस्य अर्थः अस्माभिः एवं मूह्यते यत् यदि रात्रौ कुण्डलिनी दिवि कुण्डलिनी जागरणं क्रियते, कृष्णपक्षे क्रियते, तो तत्र अनाहतचक्रे सूर्यरश्मिभिः विषं श्राव्यते। विषस्य स्रावः भवति। अत एव ये अन्यथा अविदित्वा ये कुर्वन्ति तेषां कृते विषस्रावेण नाड्याः दूष्यन्ते, तेन वैगुण्यं भवति। आधिव्याधिभिः साधकः पीड्यते। ये तव शक्तेराराध्य देवतायाः ईदृशं पूर्वोक्तं रूपं लक्षणं स्वरूपं च विदन्ति। ये चान्ये नित्यमहर्निशं कृतस्तल्लये उद्यमः प्रयत्नो यैः तैः तान् प्रति तेषां कृते येष गन्धः सुधामयः अमृतत्वप्राप्तिरूपः। अत्र ग्रन्थ इति अर्थः कृतम्। तो अस्य ग्रन्थस्य असौ ग्रन्थः गुरुपरम्परातः येन प्राप्तं ये किं नाम ये ग्रन्थं ये भगवत्यानुग्रहेण आगमशास्त्रे ग्रन्थलाभः अपि परमेश्वरस्य अनुग्रहः मन्यते। भगवता अनुग्रहीतस्य अपि अनुग्रहीते नैव ग्रन्थलाभः। तो अतएव ये एवं विधं प्राप्तं ग्रन्थं तत्तुक्तं साधना सरणिम् अनुसृत्य ये भगवतीम् आरिराधिशन्ति ते भवन्ति अमृतमयः, अमृतत्वं प्राप्नुवन्ति। तद्विपरीतेन ये शक्तिपूजा बहिर्मुखानां सर्वं दुःखान्तमेव। ये शक्तिपूजा बहिर्मुखाः भवन्ति ये किं भवन्ति पुरारातैरन्तःपुरमसि ततस्त्वच्चरणयोः सपर्या मर्यादा तरलकरणानामसुल्लभ। तथा ये ते दशशतमुखाद्या दिविशदाः तवद्वारोपान्तस्थितिविरणिमात्या विरमराः। अमराः दशशतमुखादि अमराः तवद्वारोपान्तः अणिमादिसिद्धिपर्यवसिताः भवन्ति।
अर्थात यतो हि तरलकरणात् ते देवताः अन्योन्य स्पृहा और न जाने किं किं प्रपंचम अनुसरन्ति, अतएव एतेषां तरलकरणानां देवानां तव सपर्या मर्यादा न सुलभा। अत्रापि पुक्तं नायमात्मा बलहीनेन लभ्यः भूत्यैन प्रमदितव्यं कुशलान्न प्रमदि संग्रहोष्टरुक्रमः। तो अत्र बलविकरणाय नमो बलाय बलप्रमदनाय नमो। बल इति नाम बलशक्तिमेव बलस्वरूपां भवन्ति। वस्तुगत्या अज्ञानमेव दारिद्र्यं, ततः नाशश्चैतन्यप्राप्तैव चित्तशक्तिरूपायाः शक्तेराश्रयः शरीरभृता करणीयाः। ये अस्माभिः अस्य विस्तरः यः अधिगतम्, इदानीम् अग्रिमम् अध्येष्यामः। यः प्रमज्जयति मूढचेतसं यः प्रमज्जयति मूढचेतसं कारयत्यपि स एष धीमतः तारयत्यपि स एष धीमतः येन तद्भवसुधां बुधिं शिवे येन तद्भावसुधां बुधिः शिवे येन तद्भवसुधां बुधिः शिवे येन तद्भवसुधां बुधिः शिवे यज्जुषां वहति निस्तरङ्गताम् यज्जुषां वहति निस्तरङ्गताम् यः प्रमज्जयसि मूढचेतसं तारयत्यपि स एष धीमतः। धीमतः तारकम् और मूढ़ानामपि समुद्धारकः। यतो हि शक्तिसाहचर्य भावुकानां इतरां हितावः इति प्रस्तौति। मूर्खः तत्र अय्ययि इति व्याहरन् वर्तते। मूर्खान् यः प्रमज्जयति मूढचेतसां चेतांसि चतुराणां मूर्खाणां प्रमज्जकः चतुराणां समुद्धारकः तारयत्यपि स एष धीमतः। यत्र मूढचेतांसि मूढाः यत्र प्रमज्यन्ते तत्र निरतिशय अतीव गभीराशयत्वात् यत्र मूर्खाः तत्र परम्पारं नेतुं न शक्नुवन्ति। तत्र अर्धगाम्भीर्ये व्यामुह्यमानाः मंदशेमुषिकाः तत्र प्रमज्यन्ते। समुद्धारकः प्रमज्जकः चतुराणां मूर्खाणां प्रमज्जकः। मूर्खा तत्रैव प्रमज्यन्ते। मूढचेतसं तारयत्यपि स एष धीमतः। धीमतां बुद्धिमतां गुरुपरम्परा सनाथीभूतानाम् अयं ग्रन्थः तारयत्यपि। येन तदभवसुधां बुधिः शिवे यज्जुषां वहति निस्तरङ्गतां। येन तदभवसुधां बुधिः हे शिवे यज्जुषां वहति निस्तरङ्गतां स्वात्मविश्रान्तिं प्रापयति। तो ये मूढचेतांसि येषां स्वात्मविश्रान्त्यर्थं कश्चित् यत्नं न भवति, अतएव एतेषां ये पूर्वमेव तत्र मज्जने संसारावर्ते ये निमग्नाः सन्ति तेषाम् अनात्मन्येव आत्मबलात् तत्रैव पातयति। प्रतिबधनात्यभीकान् ये सृक्चन्दनमनितादि ऐहिकामुष्मुक इन्द्रिय विषेन्द्रिय सन्निकर्ष जन्येषु भोगेषु परिमिताः तान् भोगान् प्रापयति, किन्तु भोगानां प्रापणम् एव तेषां निबन्धनम्। यां भगवती उपचिकीर्षति तान् तेभ्यः तेषु निर्वेदं जनयित्वा शक्तेः संजारेण ते स्वात्मविश्रांतो निस्तरङ्गमहाम्बुधो स्वप्रकाश शिवात्मभावं प्रापयति। तो एवं भगवत्या यद्यपि अत्र स्पष्टतया भवति भुक्तिश्च मुक्तिश्च करस्थैव, किन्तु ये केवलं मोक्षमात्रम् इच्छन्ति तेषां ते तु अतीव धन्याः। तेषां कृते तु किमपि आयासः न भवति। किन्तु ये मोक्षं भोगम् इच्छन्ति, भोगम् एव इच्छन्ति, ते बहिर्मुखतया संसाराम्बुधौ निपात्यन्ते। ये भुक्तिमपि इच्छन्ति मोक्षं च इच्छन्ति पुत्रगदीक्षादि विधानेन तेषां भोगादिकं सम्पाद्य ते इहलोके सुखं भुक्त्वा अन्ते चापि परां गतिम् इति रीत्या ते भोगं भुक्त्वा ऐहिकम् अपि भुक्त्वा ऐहिकामुष्मिकान् भोगान् सम्पाद्यते। ते तत्र पारमार्थिकम् अपि तेषां फलं भवति और इहलोकेऽपि ते भवन्ति सुखिनः सुखं तिष्ठन्ति। विमर्शशक्तिरेव भोगप्रदातृत्वं मोक्षप्रदातृत्वं भवति। तो यतो हि ये अयं ग्रन्थः
विमर्श प्रत्यवमर्शात्मिका शक्तिः परमेश्वरस्य विमर्शरूपिण्याः कालकर्षिण्याः स्तवनपरः वर्तते। अत एव तस्याः परिशीलनेन प्रसादेन वा उभयथा भोगश्च प्राप्यते मोक्षश्च प्राप्यते, किन्तु प्रेयो मन्दः योगक्षेमात् वृणीते इति न विस्मर्तव्यम्। प्रेयः मन्दः योगक्षेमात् वृणीते। मंदः अर्थात ये शास्त्रेषु किं वो आवेक्षा गर्भवासादि कर्मजा गतयः नृणां श्रुतिस्मृति इतिहास पुराणादिभ्यः शास्त्र सज्जन संप्रगादिभ्यः यः ऐहिकेषु भोगेभ्यः अनिर्विण्णाः भोगेषु अनिर्विण्णाः भोगेभ्यः न विरक्ताः तेषां कृते भूय एव भोगादिषु तत्र भोक्तृभोग्य तारतम्ये निक्षिपति भगवती। और तद विपरीतेन एकान्ततः मोक्षाभिलाषान् ततः तत्र प्रमात्र प्रमाण प्रमेय त्रिपुटी व्यामोहात् उद्धृत्य और स्वप्रकाशात्म चैतन्य स्वसंविदाकारतया अवस्थापयति, निस्तरंग स्वभावं प्रापयति, विश्रांतिं प्रापयति। ये उभयथा विद्यन्ते। ये तावता आसीत् निर्वाण दीक्षायाः रूपेण यदवा छेदनिका दीक्षा रूपेण ये केवलं मोक्षैकाभिलाषाः उत्तमाधिकारिणः शाम्भवावेश सम्पन्नाः तेषां निस्तरंगावस्था न दुर्लभः। किन्तु ये हि किञ्चित् भोगासक्त्या बहिर्मुखतया भोगान् इच्छन्ति तेषाम् आदौ पुत्रकदीक्षाविधौ भोगान् सम्पाद्य तदनन्तरं भोगेभ्यः तस्य निर्वेदं कारयित्वा भोगेभ्यः सतु निर्विण्णः सन् मोक्षाय यतमानः आत्मनः नित्यशुद्धबुद्धमुक्तस्वरूपं च प्रत्यभिजानाति। इदानीं शक्तेः प्रकाशविमर्शसङ्घट्टरूपतां निर्धारयन् तस्याः विमर्शरूपतया पृथिवीरूपत्वम् अपि अक्षुण्णम् इति शास्त्रीयं यौक्तिकं च तथ्यम् उद्घाटयन् स्तुतिमुखेन वर्णयति। तो शक्तेः प्रकाशविमर्शसङ्घ तत्र एकस्मिन्नेव वस्तुनि शिवशक्तिभेदविभागं कल्पनां कुर्मः। शिवशक्तिभेदकल्पनां कुर्मः। कस्मिंश्चित् आलेख्यविशेषे एकस्मिंश्चित् चित्रे एकस्मात् पार्श्वात् अवलोकिते सति गजः प्रतीयते, अपरस्मात् अवलोकिते सति वृषभः प्रतीयते। एकस्मिन्नालेख्यविशेषे गजवृषभयोराकृतिवत्। तो तत्र शाक्त प्राधान्येन तत्त्वस्य प्रत्यगतत्त्वस्य निरूपणं कुर्वतः महाकविना अस्मिन् शक्तेः प्रकाशविमर्शसङ्घट्टरूपतां प्रतिपादितं निर्धारयन् तस्याः विमर्शरूपतया पृथ्वीरूपत्वम् अपि अक्षुण्णम् इति शास्त्रीयं यौक्तिकं। पृथ्वीरूपत्वम् अक्षुण्णं विमर्शरूपत्वात् विमर्शशक्तिः ये शैवागमिकाः निरूपयन्ति गुडपिण्डस्यैव मधुरतां न मुञ्चति। इक्षुखण्डे इक्षुसारे सान्द्र इक्षुसारे राव इति पदवाच्ये गुडपिण्डे और यथा सिकता मिश्री श्रीखंड प्रभृतिषु माधुर्यं यथावत् वर्तते, माधुर्यं यावत् वर्तते एवं शिवादि क्षित्यन्तेषु धरण्यन्तेषु तत्त्वेषु इक्षुखण्डस्य इक्षुसारस्य माधुर्यादिवत् शिवतत्त्वं शिवः तान् माधुर्यादिवत् व्याप्नोति। तो अत्र पृथिवी तत्त्वस्यापि पृथिवीरूपत्वम् अपि अक्षुण्णम्। एकया रीत्या आगमिकेषु एव केषाञ्चित् मते एकैकस्मिन् तत्त्वे तत्र ये मन्ये ये मृगेन्द्रागमरीत्या भवति, अन्यत्र कश्चित् रीत्या एकैकस्मिन् तत्त्वे सर्वेषाम् अवशिष्टानां 35 तत्त्वानां समावेशः विद्यते। अर्थपञ्चकसुधा प्रपूरिते यदवामृतनिधौ सुखप्लवे पठ्यताम्। अर्थपञ्चकसुधा प्रपूरिते अर्थपञ्चकसुधा प्रपूरिते यद्भवामृतनिधौ सुखप्लवे यद्भवामृतनिधौ सुखप्लवे पद्यतां वहसि संविदिन्दिरा पत्यतां वासि संविदिन्दिरा धामवस्तु तदु मे वपुस्तव।
धामवस्तु तदुमेव पुस्तव। हे उमा यत्र यस्मिन् संविदि संवित् रूपिण्यां चित्शक्त्यां यत्र पद्यतां वहसि, पद्यताम् अत्र पद्य इति अर्थस्य पदम् अस्मिन् इति दृश्यम् इति अर्थः कृतम्, अन्यत्र पद्यतां वहसि पद्यः कर्दमः, क्वचित् पद्यः पंग इति पर्याय, तो पद्यः कर्दमः, कर्दमेन प्रजाभूता मयि संभव कर्दम, मयि संभव कर्दम। अग्रे किं वर्तते? श्रियं वासय मे लोके। श्रियं वासय मे कुले मातरं पद्म मालिनी। देव्याः स्तवो ये कर्दमेन प्रजाभूता, कर्दमः भवति कारणारणवे कलिलावस्था, कारणावस्थायां कलिलावस्थायाः एव पर्यायः कर्दमः। तो तत्र पद्य इति अर्थस्य कलिलम् इति अर्थे कृते सति पद्यतां वहसि संविदिन्दिरा, धाम वस्तु हे उमे तद तव वपुः कारणारणवे कलिलावस्थायां यत् कलिलावस्थायां यत् संवित शक्तेः सांद्र घनीभूतावस्थायां यत् रूपं भवति तत् तव वपुः तव शरीरम्। अर्धपंचक सुधा प्रपूरिते अर्धपंचक शब्द स्पर्श रूप रस गंध यदवा पृथ्वी तेज वायु आकाश इत्यादि अमृतेन प्रपूरितं यद भव संसार रूपी अमृत निधौ अमृत निधौ सुखप्लवे यद पद्यतां वहसि, तत्र पद्यताम् अर्थात् तत्र प्रवाह रूपतां वहसि। ये पद्यः पद इति प्रापणार्थक धातुः भवति, प्राप्य प्राप्तस्य। तो तत्र आधारभौमित्वं वहसि, तस्य आधारस्य काठिन्यं भवति, काठिन्यं पृथ्वीगुणम्, अतएव तव यत् पृथ्वीरूपं पार्थिवं यत् रूपं भवति तत् भवत्याः शरीरम् एव। एवं तत्र पद्मरुचिवेद्यं वेद्यमण्डले इत्यस्य अग्रे भविष्यति। पद्मताम् इति पाठः समीचीनं प्रतीयते। अमृताम् अमृत निधौ सुखप्लवे पद्मतां वहसि संविदिन्दिरा। इंदिरा भवति लक्ष्मी, लक्ष्मी पर्यायः भवति इंदिरा। तो इंदिरा पद्मतां वहसि पद्यताम् इति स्थाने पद्मताम् इति पाठः स्यात् चेत्, ये केनचित् येन अपलोड् कृतं तेनापि अत्र प्रश्नचिह्नं दत्तं, तो पद्मताम् इति पाठे अर्थः सुस्पष्टतरः जायते। पद्यतां पद्मतां वहति, पद्मे स्थितां पद्मवर्णां तामिहो पह्वये श्रियम्। पद्मानने पद्मिनी पद्मौरु पद्माक्षी पद्मसंभवे तन्मे भजसि पद्माक्षी येन सौख्यं लभाम्यहम्। तो यत्र सुखसंप्लवे अमृतनिधौ अर्धपञ्चकसुधा प्रपूरिते तत्र सर्वेषां तत्र सान्द्रभावः पद्मस्य संवित इंदिरा संवित शक्ति रूपिणी या लक्ष्मी योग लक्ष्मी पद्मतां वहति पद्म रूपेण विराजमानाः हे धाम वस्तुः तस्यभ्यन्तरे इंदिरा धामे या वस्तुः यत् वस्तुः तत् हे उमे हे भगवती तव वपुः तव कलेवरं तव अभिव्यक्तं रूपं तद तव व्यक्तिः वर्तते। चलो अग्रे अस्य श्वः अस्य अर्थः अत्र व्याख्याता महाशयेन किं कृतं तत् श्वः विचारयिष्यामः। ओम नमो अहं पदार्थाय लोकानां सिद्धिः तवे सच्चिदानंद रूपाय शिवाय परमात्मने। ओम नमः शिवाय सततं पंचकृत्य विधायिने चिदानंद स्वात्मा परमार्था भवासि। प्रणम्यन्ते स्वामी चरणं। प्रणम्यन्ते स्वामी चरण। नमो नारायण। नमो नारायण। प्रणम्यन्ते स्वामी।